अथ 36 सर्गः। उक्तवाक्ये मनो तस्मिन्नुभौ राघवलक्ष्मणौ प्रतिनन्द्य कथाम् वीरावूचतुर्मुनिपुङ्गवम्। धर्मयुक्तमिदम् ब्रह्मन् कथितम् परमम् त्वया, दुहितुः शैलराजस्य ज्येष्ठाया वक्तुमर्हसि। विस्तरम् विस्तरज्ञोऽसि दिव्यमानुषसम्भवम्, त्रीन्पथो हेतुनाकेन प्लावयेल्लोकपावनी। कथम् गङ्गा त्रिपथगा विश्रुता सरिदुत्तमा, त्रिषु लोकेषु धर्मज्ञकर्मभिः कैः समन्विता। तथा ब्रुवति काकुत्स्थे विश्वामित्रस्तपोधनः, निखिलेन कथाम् सर्वाम् ऋषिमध्ये न्यवेदयत्। पुरा रामकृतोद्वाहः शितिकण्ठो महातपाः, दृष्ट्वा च भगवान् देवीम् मैथुनायोपचक्रमे। तस्य सङ्क्रीडमानस्य महादेवस्य धीमतः, शितिकण्ठस्य देवस्य दिव्यम् वर्षशतम् गतम्। न चापि तनयो राम तस्यामासीत् परन्तप, सर्वे देवाः समुद्युक्ताः पितामहपुरोगमाः। यदि होत्पद्यते भूतम् कस्तत्प्रतिसहिष्यति, अभिगम्य सुराः सर्वे प्रणिपत्येदमब्रुवन्। देवदेव महादेव लोकस्यास्य हिते रता, सुराणाम् प्रणिपातेन प्रसादम् कर्तुमर्हसि। न लोकाधारयिष्यन्ति तव तेजः सुरोत्तमा, ब्राह्मेण तपसा युक्तो देव्या सह तपश्चर। त्रैलोक्यहितकामार्थम् तेजस्तेजसि धारय, रक्ष सर्वानिमान् लोकान्नालोकम् कर्तुमर्हसि। देवतानाम् वचः श्रुत्वा सर्वलोकमहेश्वरः, बाढमित्यब्रवीत् सर्वान् पुनश्चेदमुवाचः। धारयिष्याम्यहम् तेजस्तेजसैव सहो मया, त्रिदशाः पृथिवी चैव निर्वाणमधिगच्छतु। यदिदम् क्षुभितम् स्थानान्मम तेजो ह्यनुत्तमम्, धारयिष्यति कस्तन्मे ब्रुवन्तु सुरसत्तमाः। एवमुक्तास्ततो देवाः प्रत्योचुर्वृषभध्वजम्, यत्तेजः क्षुभितम् ह्यद्य तद्धरा धारयिष्यति। एवमुक्तः सुरपतिः प्रमुमोच महाबलः, तेजसा पृथिवी येन व्याप्ता स गिरिकानना। ततो देवाः पुनरिदमूचुश्चापि हुताशनम्, आविशत्वम् महातेजो रौद्रम् वायुसमन्वितः। तदग्निना पुनर्व्याप्तम् सञ्जातम् श्वेतपर्वतम्, दिव्यम् शरवणम् चैव पावकादित्यसन्निभम्। यत्र जातो महातेजाः कार्तिकेयोऽग्निसम्भवः, अथो माम् च शिवम् चैव देवाः सर्षिगणास्तथा। पूजयामासुरत्यर्थम् सुप्रीतमनसस्तदा, अथ शैलसुता राम त्रिदशानिदमब्रवीत्। समन्युरशपत् सर्वान् क्रोधसंरक्तलोचना, यस्मान्निवारिता चाहम् सङ्गता पुत्रकाम्यया। अपत्यम् स्वेषु दारेषु नोत्पादयितुमर्हथ, अद्य प्रभृति युष्माकमप्रजाः सन्तु पत्नयः। एवमुक्त्वा सुरान् सर्वान् शशाप पृथिवीमपि, अवनेनैकरूपा त्वम् बहुभार्या भविष्यसि। न च पुत्रकृताम् प्रीतिम् मत्क्रोधकलुषीकृता, प्राप्स्यसि त्वम् सुदुर्मेधो मम पुत्रमनिच्छति। तान् सर्वान् पीडितान् दृष्ट्वा सुरान् सुरपतिस्तदा, गमनायोपचक्राम दिशम् वरुणपालिताम्। स गत्वा तप आतिष्ठत् पार्श्वे तस्योत्तरे गिरेः, हिमवत्प्रभवे शृङ्गे सह देव्या महेश्वरः। एष ते विस्तरो राम शैलपुत्र्या निवेदितः, गङ्गायाः प्रभवम् चैव शृणु मे सह लक्ष्मण। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 36 सर्गः।